ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः। अथ दशमोऽध्यायः। श्री भगवान उवाच। श्री भगवान उवाच। भूय एव महाबाहो। भूय एव महाबाहो। शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। वक्ष्यामि हितकाम्यया। श्रीभगवान् उवाच। भूय एव महाबाहो। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुःसुरगणाः। न मे विदुःसुरगणाः। प्रभवन्न महर्षयः। प्रभवन्न महर्षयः। अहमादिर्हि देवानाम्। अहमादिर्हि देवानाम्। महर्षीणां च सर्वशः। महर्षीणां च सर्वशः। न मे विदुःसुरगणाः। प्रभवन्न महर्षयः। अहमादिर्हि देवानां। महर्षीणां च सर्वशः। यो माम् अजमनादिञ्च। यो माम् अजमनादिञ्च वेति लोकमहेश्वरम्। वेति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। सर्वपापैः प्रमुच्यते। यो माम् अजमनादिञ्च वेति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः। बुद्धिर्ज्ञानमसम्मोहः। क्षमा सत्यं दमः शमः। क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावः। सुखं दुःखं भवो भावः। भयं च भयमेव च। भयं च भयमेव च। बुद्धिर्ज्ञानमसम्मोहः। क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावः। भयं च भयमेव च। अहिंसा समता तुष्टिः। अहिंसा समता तुष्टिः। तपोदानं यशो यशः। तपोदानं यशो यशः। भवन्ति भावा भूतानां। भवन्ति भावा भूतानां। मत्त एव पृथग्विदाः। मत्त एव पृथग्विदाः। अहिंसा समता तुष्टिः। तपोदानं यशो यशः। भवन्ति भावा भूतानां। मत्त एवे पृथग्विदाः। महर्षयः सप्त पूर्वे। महर्षयः सप्त पूर्वे। चत्वारो मनवस्तथा। चत्वारो मनवस्तथा। मद्भावा मानसा जाताः। मद्भावा मानसा जाताः। येषां लोक इमाः प्रजाः। येषां लोक इमाः प्रजाः। महर्षयः सप्त पूर्वे। चत्वारो मनवस्तथा। मद्भावा मानसा जाताः। येषां लोक इमाः प्रजाः। एतां विभूतिं योगञ्च। एतां विभूतिं योगञ्च मम यो वेति तत्त्वतः। मम यो वेति तत्त्वतः। सोऽविकम्पेन योगेन।
सोऽविकम्पेन योगेन युज्यते नात्र संशयः। युज्यते नात्र संशयः। एतान् विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः। अहं सर्वस्य प्रभवः। मत्तः सर्वं प्रवर्तते। मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते माम्। इति मत्वा भजन्ते माम्। बुधा भावसमन्विताः। बुधा भावसमन्विताः। अहं सर्वस्य प्रभवः। मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते माम्। बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणाः। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम्। बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यम्। कथयन्तश्च मां नित्यम्। तुष्यन्ति च रमन्ति च। तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यम्। तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम्। भजतां प्रीतिपूर्वकम्। ददामि बुद्धियोगन्तं। ददामि बुद्धियोगन्तं। येन माम् उपयान्ति ते। येन माम् उपयान्ति ते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम्। ददामि बुद्धियोगन्तं। येन माम् उपयान्ति ते। तेषाम् एवानुकम्पार्थम्। तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजन्तमः। अहम् अज्ञानजन्तमः नाशयाम्यात्मभावस्तः। नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता। ज्ञानदीपेन भास्वता। तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजन्तमः नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता। अर्जुन उवाच। अर्जुन उवाच। परं ब्रह्म परं धाम। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं। पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आदिदेवमजं विभुम्। अर्जुन उवाच। परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आहुस्त्वां ऋषयः सर्वे। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा। देवर्षिर्नारदस्तथा असितो देवलो व्यासः। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। स्वयं चैव ब्रवीषि मे। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतदृतं मन्ये। सर्वमेतदृतं मन्ये
यन्मां वदसि केशव, यन्मां वदसि केशव, नहि ते भगवन् व्यक्तिं, नहि ते भगवन् व्यक्तिं, विदुर्देवान दानवाः, विदुर्देवान दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव, नहि ते भगवन् व्यक्तिं, विदुर्देवान दानवाः। स्वयमेवात्मनात्मानं, स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम, वेत्तत्वं पुरुषोत्तम। भूतभावन भूतेश, भूतभावन भूतेश, देवदेव जगत्पते, देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम, भूतभावन भूतेश, देवदेव जगत्पते। वक्तुमर्हस्य शेषेण, वक्तुमर्हस्य शेषेण, दिव्याह्यात्मविभूतयः, दिव्याह्यात्मविभूतयः। याभिर्विभूतिर्भिर्लोकान्, याभिर्विभूतिभिर्लोकान्, इमां त्वं व्याप्य तिष्ठसि, इमां त्वं व्याप्य तिष्ठसि। भक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः, याभिर्विभूतिभिर्लोकान्, इमां त्वं व्याप्य तिष्ठसि। कथं विद्यामहं योगिं, कथं विद्यामहं योगिं, स्त्वां सदा परिचिन्तयन्, स्त्वां सदा परिचिन्तयन्। केषु केषु च भावेषु, केषु केषु च भावेषु, चिन्त्योऽसि भगवन्मया, चिन्त्योऽसि भगवन्मया। कथं विद्यामहं योगिं, स्त्वां सदा परिचिन्तयन्, केषु केषु च भावेषु, चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं, विस्तरेणात्मनो योगं, विभूतिं च जनार्दन, विभूतिं च जनार्दन। भूय कथय तृप्तिर्हि, भूय कथय तृप्तिर्हि, शृण्वतो नास्ति मे मृतम्, शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं, विभूतिं च जनार्दन, भूय कथय तृप्तिर्हि, शृण्वतो नास्ति मे मृतम्। श्री भगवान उवाच, श्री भगवान उवाच, हन्तते कथयिष्यामि, हन्तते कथयिष्यामि, दिव्याह्यात्मविभूतयः, दिव्याह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ, प्राधान्यतः कुरु श्रेष्ठ, नास्त्यन्तो विस्तरस्य मे, नास्त्यन्तो विस्तरस्य मे। श्री भगवान उवाच, हन्तते कथयिष्यामि, दिव्याह्यात्मविभूतयः, प्राधान्यतः कुरु श्रेष्ठ, नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश, अहमात्मा गुडाकेश, सर्वभूताशयस्थितः, सर्वभूताशयस्थितः। अहमादिश्च मध्यञ्च, अहमादिश्च मध्यञ्च, भूतानाम् अन्त एव च, भूतानाम् अन्त एव च। अहमात्मा गुडाकेश, सर्वभूताशयस्थितः,
अहमादिश्च मत्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुः आदित्यानाम् अहं विष्णुः ज्योतिषां रविरंशुमान् ज्योतिषां रविरंशुमान् मरीचेर्मरुतामस्मि मरीचेर्मरुतामस्मि नक्षत्राणाम् अहं शशि नक्षत्राणाम् अहं शशि आदित्यानाम् अहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना भूतानाम् अस्मि चेतना वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि वसूनां पावकश्चास्मि मेरुशिखरिणामहम् मेरुशिखरिणामहम् रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोदसाञ्च मुख्यं माम् पुरोदसाञ्च मुख्यं माम् विद्धि पार्थ बृहस्पतिं विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सेनानीनाम् अहं स्कन्दः सरसामस्मि सागरः सरसामस्मि सागरः पुरोदसाञ्च मुख्यं माम् विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः स्थावराणां हिमालयः महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणाम् अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः सिद्धानां कपिलो मुनिः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः श्रवसमश्वानां
विद्धि माम् अमृतोद्भवम् विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणाम् ऐरावतं गजेन्द्राणाम् नराणां च नराधिपम् नराणां च नराधिपम् उच्चैः श्रवसमश्वानाम् विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणाम् नराणां च नराधिपम् आयुधानाम् अहं वज्रम् आयुधानाम् अहं वज्रम् धेनूनाम् अस्मि कामधुक् धेनूनाम् अस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः प्रजनश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः सर्पाणाम् अस्मि वासुकिः आयुधानाम् अहं वज्रम् धेनूनाम् अस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानाम् अनन्तश्चास्मि नागानाम् वरुणो यादसामहम् वरुणो यादसामहम् पितॄनामर्यमा चास्मि पितॄनामर्यमा चास्मि यमसंयमतामहम् यमसंयमतामहम् अनन्तश्चास्मि नागानाम् वरुणो यादसामहम् पितॄनामर्यमा चास्मि यमसंयमतामहम् प्रह्लादश्चास्मि दैत्यानाम् प्रह्लादश्चास्मि दैत्यानाम् कालः कलयतामहम् कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम् वैनतेयश्च पक्षिणाम् प्रह्लादश्चास्मि दैत्यानाम् कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम् पवनः पवतामस्मि पवनः पवतामस्मि रामशस्त्रभृतामहम् रामशस्त्रभृतामहम् जशानामकरश्चास्मि जशानामकरश्चास्मि स्रोतसामस्मि जाह्नवी स्रोतसामस्मि जाह्नवी पवनः पवतामस्मि रामशस्त्रभृतामहम् जशानामकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च सर्गाणाम् आदिरन्तश्च मध्यं चैवाहमर्जुन मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानाम् अध्यात्मविद्या विद्यानाम् वादः प्रवदतामहम् वादः प्रवदतामहम् सर्गाणाम् आदिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानाम् वादः प्रवदतामहम् अक्षराणाम् अकारोऽस्मि अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकस्य च द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः अहमेवाक्षयः कालः धाताहं विश्वतोमुखः धाताहं विश्वतोमुखः अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकस्य च
अहमेवाक्षयः कालः धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणाम् कीर्तिश्रीर्वाक्च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा स्मृतिर्मेधा धृतिः क्षमा मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नाम् बृहत्साम तथा साम्नाम् गायत्री छन्दसामहम् गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः ऋतूनां कुसुमाकरः बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् सत्वं सत्त्ववतामहम् द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः मुनीनामप्यहं व्यासः कवीनामुशना कविः कवीनामुशना कविः वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानाम् मौनं चैवास्मि गुह्यानाम् ज्ञानं ज्ञानवतामहम् ज्ञानं ज्ञानवतामहम् दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानाम् ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां यच्चापि सर्वभूतानां बीजं तदहमर्जुन बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् न तदस्ति विना यत् स्यात् मया भूतं चराचरं मया भूतं चराचरं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप विभूतीनां परन्तप एष तुद्देशतः प्रोक्तः एष तुद्देशतः प्रोक्तः
विभूतेर्विस्तरो मया विभूतेर्विस्तरो मया नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमद् ऊर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवम् यद्यद् विभूतिमत्सत्त्वं श्रीमद् ऊर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवम् अथवा बहुनैतेन किन्यातेन तवार्जुन विस्तभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् अथवा बहुनैतेन किन्यातेन तवार्जुन विस्तभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18:71. Shraddhavananasuyascha Shrinuyadapi yo narah sopi muktas shubhal lokan prapnuyat punya karmanam. Let's see the meaning. The person who has trust in this Shastra and who does not find fault with this Shastra, even if he merely listens to this teaching, let me repeat again, even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So, please subscribe to my YouTube channel Gita Reciting at Your Convenience. And more importantly, please like and share this video because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.